मिथुने स्वातिजं विष्णो रथांशधन्विनःपुरे प्रपद्येष्वसुरं विष्णोर् विष्णुचित्तं पुरःशिखम् गुरुमुखमनधीत्य प्राह वेदानशेषान् नरपतिपरिकृप्तं शुल्कमादातु कामः श्वशुरममरवन्द्यं रङ्गनाथस्य साक्षात् द्विजकुलतिलकन्तं विष्णुचित्तं नमामि आराधनेन वटपत्रशयानविष्णोः पद्मामुकुन्दभवने गरुडांशजातः शिष्यो द्विजस्तु वरवेत्रवती सखस्य तद्विष्णुचित्तचरणौ शरणं प्रपद्ये मूर्ध्नोद्वहत्यपि च गोपशिशुत्वनाट्यं वृन्दाटवीमटतिपीतपटे परस्मिन् स्वाभाविकीरतिरमुष्य बभूव पुंसि श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये दूरे दुषां सुमनसां मनसां मुनीनां देवद्विषामपि तु प्रेमजुषाम दूरे प्रेमीह यो शिखि शिखण्डशिखे बभूव श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये पुष्पैः प्रियैः कमलपाटलचम्पकाद्यैः मालां विधाय परिधाप्य गले स्पभर्तुः न्यग्रोधपत्रशयनाङ्घ्रिसरोजभृङ्गः श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये न्यग्रोधपत्रशयनो भगवान् दयाब्धिः स्वप्ने वनाय जगतो यमुवाच देवः तत्त्वं परं सदसि निर्णयपाण्ड्यपस्य श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये आज्ञापितो भगवता विधिदेशिकेन प्रोद्यत्प्रभाकर इवा प्रतिमा प्रभावः सद्यः सभान्वरमलङ्कृतवान् सुधौतं श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये सम्पूजितस्य स पुरोहितभूमिपेन भासाकुबोधदिवसान्धतमांसिनेषुः हृष्टाः सुबोधबुधपद्मवनालिवृन्दाः श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये विष्णुः स एव भगवानखिलाण्डहेतुः ब्रह्मेशिवदशरणं परमस्ति तत्त्वम् निर्णीतवान् सदसि वेद इवात्तमूर्तिः श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये स
सर्वेतिहास निगमागम सम्मतैक्यम् यस्मिन् प्रबोधयति तोरणबद्धशुल्कम् छिन्न स्वयं निपतितं धनमाददेयः श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये राजा च सर्वजनतामुमरं प्रणेमुः सम्मे निरेष्य हृदयाम्बुजवास विष्णुम् श्रीविष्णुचेत्त इति यः प्रथितस्ततोऽभूत् श्रीविष्णुचेत्त चरणौ शरणं प्रपद्ये सम्मानितो नृपतिना प्रतियन् सुहृष्टः श्रीमाधवेन सदयं तदनिष्टशङ्कः सन्मङ्गलाशिषमसौ कृतवान् प्रबन्धम् श्रीविष्णुचित्तचरणौ शरणं प्रपद्ये वृन्दावने विहरणं व्रजसुन्दरीभिः देवारिमुक्तिदिति जारिनिबन्धनादि वेत्यादि कृष्ण भगवच्चरितामृताशी श्रीविष्णुचित्तचरणौ शरणम्।